दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्यद्वादशनामानि गणेशस्य समाहित यः पठेत्तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम् सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं तु दशमं तु विनायकम् एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम् विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमम् भायार्थी लभते भार्या मोक्षार्थी परं पदम् इति गणेशस्तोत्रम् दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः
गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते मुख्यद्वादश नामानि गणेशस्य समाहित। यः पठेत्तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमम्। भायार्थी लभते भार्या मोक्षार्थी परं पदम्। इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप।
धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः 12 नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्य12 नामानि गणेशस्य समाहित। यः पठेत् तुष्टिभोक्तानि स लभेत् सिद्धिमुत्तमां। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं 12 मन्त्रनायकं। पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमं। भायार्थी लभते भार्या मोक्षार्थी परं पदम्। इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे। वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक। श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान्। दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः। प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। 12 नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा।
संग्रामे संकटे चैव विघ्नस्तस्य न जायते। मुख्यद्वादश नामानि गणेशस्य समाहित। यः पठेत्तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं। पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थे पुत्रमुत्तमम्। भायार्थे लभते भार्या मोक्षार्थे परं पदम्। इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे। वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक। श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान्। दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः। प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते। मुख्यद्वादश नामानि गणेशस्य समाहित। यः पठेत्तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्।
सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं तु दशमं तु विनायकम् एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम् विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमं भायार्थी लभते भार्या मोक्षार्थी परं पदम् इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्यद्वादशनामानि गणेशस्य समाहित। यः पठेत् श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम्।
विद्यार्थी लभते विद्यां पुत्रार्थे पुत्रमुत्तमं भायार्थे लभते भार्या मोक्षार्थे परं पदम् इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते मुख्यद्वादश नामानि गणेशस्य समाहित। यः पठेत्तु श्रीभोक्तानि स लभेत् सिद्धिमुत्तमाम् प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थे पुत्रमुत्तमं भायार्थे लभते भार्या मोक्षार्थे परं पदम्। इति गणेशस्तोत्रम्।
दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्यद्वादश नामानि गणेशस्य समाहित यः पठेत्तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम् सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं तु दशमं तु विनायकम् एकादशं गणपतिं द्वादशं मन्त्रनायकम् पठते शृणुते यस्तु गणेशस्तवमुत्तमम् विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमम् भायार्थी लभते भार्या मोक्षार्थी परं पदम् इति गणेशस्तोत्रम् दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः
गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्यद्वादश नामानि गणेशस्य समाहित। यः पठेत्तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमाम्। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमम्। भायार्थी लभते भार्या मोक्षार्थी परं पदम्। इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप।
धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः 12 नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्य12 नामानि गणेशस्य समाहित। यः पठेत् तुष्टिभोक्तानि स लभेत् सिद्धिमुत्तमां। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं 12 मन्त्रनायकं। पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमं। भायार्थी लभते भार्या मोक्षार्थी परं पदम्। इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे। वामे मोदकपूर्णपात्रपरशु नागोपक्विति त्रिद्रक। श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान्। दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः। प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। 12 नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा।
संग्रामे संकटे चैव विघ्नस्तस्य न जायते। मुख्यद्वादशनामानि गणेशस्य समाहित। यः पठेत् श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं। पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमम्। भायार्थी लभते भार्या मोक्षार्थी परं पदम्। इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे। वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक। श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान्। दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः। प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते। मुख्यद्वादशनामानि गणेशस्य समाहित। यः पठेत् श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्।
सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं तु दशमं तु विनायकम् एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम् विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमम् भायार्थी लभते भार्या मोक्षार्थी परं पदम् इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशाधीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्यद्वादश नामानि गणेशस्य समाहित। यः पठेत् तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमां प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम्।
विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमं भायार्थी लभते भार्या मोक्षार्थी परं पदम्। इति गणेशस्तोत्रम्। दक्षिणहस्तपद्मयुगुले दन्ताक्षसूत्रे शुभे वामे मोदकपूर्णपात्रपरशु नागोपविति त्रिद्रक श्रीमान् सिंहयुगासन श्रुतियुगे शङ्खो वहन्मौलिमान् दिशादीश्वरपुत्र एष भगवान् लम्बोदर शर्मणः। गणानामधिपश्चण्डो गजवक्त्रस्त्रीलोचनः प्रसन्नो भवतां नित्यं वरदाता विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिप। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि गणेशस्य महात्मनः। यः पठेत् शृणुयाद्वापि सर्वविघ्नहराणि वै विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते मुख्यद्वादश नामानि गणेशस्य समाहित। यः पठेत्तु श्रीवोक्तानि स लभेत् सिद्धिमुत्तमाम्। प्रथमं वक्रतुण्डतु चैकदन्तं द्वितीयकम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं तु दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं मन्त्रनायकं पठते शृणुते यस्तु गणेशस्तवमुत्तमम्। विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमुत्तमं भायार्थी लभते भार्या मोक्षार्थी परं पदम्। इति गणेशस्तोत्रम्।